ओं नमो वेंकटेशाय श्रीवार अनुग्रहंतो सकल प्रपंच मानवाळि योगक्षेममुल कोरकु तिरुमल तिरुपति देवस्थानमुलु तिरुमल क्षेत्रंलो साक्षात् श्रीवारी सन्निधानंलो श्री रंगनायक मंटपं द्वारा निर्वहिस्तुन्नटुवंटि कृष्ण यजुर्वेद पदपारायण ई रोजुतो नालुगु वारालु परिसमाप्तमै चक्कगा श्रीवारी अनुग्रहान्नि ప్రపంచ ప్రజలందరికి కూడాను అందిస్తూ ఉన్నది. నాలుగవ కాండ పారాయణ చేస్తూ ఉన్నాం. నాలుగవ కాండకి అగ్నికాండ అని పేరు. అగ్ని చయనానికి సంబంధించిన మంత్రములన్నీ కూడాను విపులంగా వేదమాత అనుగ్రహించింది. దాంట్లో మొదటి ప్రశ్నలో చివరి రెండు అనువాకాలు ఇప్పుడు తర్వాయి ఉన్నాయి. దాంట్లో ఆ అనువాకాల్ని ప్రారంభం చేసుకోబోతున్నాం. ఎవరు కూడా ధర్మానికి హాని కలిగించరాదు, ధర్మాన్ని ఎవరూ కూడా విఘటన చేయరాదు, అలా ఎవరూ చేయకుండా రక్షించవలసింది అని ఇప్పుడు ప్రారంభించేటటువంటి అనువాకంలో ప్రార్థన జరుగుతూ ఉన్నది. ఎందుకంటే ధర్మాచరణ జరిగితేనే ప్రపంచం సుఖంగా ఉంటుంది. ధర్మో విశ్వస్య జగతః ప్రతిష్ట అని వేదం చెప్తున్నది. ధర్మాచరణ లేకపోయినట్లయితే ప్రపంచం యొక్క సమతౌల్యత దెబ్బతిని అందరూ కూడాను ఇబ్బంది పడతారు. కాబట్టి ప్రపంచం సుఖంగా నడవాలి అంటే ధర్మాచరణ దానికి ఏకైక సాధనము. కాబట్టి అటువంటి ధర్మాచరణను విఘటింపజేసే వాళ్ళు ఎవరో ఉండకుండా వాళ్ళందరినీ కూడా శమింపజేసి లోకంలో అందరినీ ధార్మికులుగా ఉండేట్లు అనుగ్రహించమని శ్రీవారిని ప్రార్థన చేయటమే ఈ మహామంత్రంలోని సారాంశం. అటువంటి మహామంత్రములతో ఈరోజు పదపారాయణని ఆరంభం చేస్తున్నాం. ॐ श्री गुरुभ्यो नमः. हरिः ॐ. यतो अग्नेः यानि कानि च एति कारुणि दध्मसि ततो अस्तु तुभ्यम् इतो घृतं ततो दुषस्वादिविष्ठ्याय यतो अत्ति उपजिह्विकेत्युपाजिह्विका यतो अम्रः अपि सर्पतीत्यपि सर्पति सर्वं ततो अस्तु देहे घृतं ततो दुषस्वादिविष्ठ्या रात्रिनो रात्रिमिति रात्रिं रात्रिम् अप्रयावमित्यप्रायावं हरन्तः अश्वाया इव तिष्ठते घासम् अस्मै रायः पोषेण समिषी ईशा मदन्तः अग्ने माते प्रतिवेशा इति प्रतिवेशाः दुषामाभा पृथिव्याः समिधानमिति संविधानम् अग्निम् रायः पोषाय बृहदे हवामहे इरं मदमिति इरं मदं बृहदुक्थमिति बृहदुक्थम् इरत्रं चेतारम् अग्निम् पृतनासो सासहिम् याः सेनाः अभिपरीरित्यभिपरीः आव्याधिनीरित्या व्याधिनीः गुणाः उदा ये सेनाः ये च तस्कराः तान् ते अग्ने अभीति दधामि हास्ये दग्दुष्टाभ्याम् मलिम्लोन जम्भ्यैः तस्करान् उदा हनोभ्यामिति हनोभ्याम् सेनान् भगव इति भगाः तान् त्वम् खादा सुखादिकानिति सुखादिकान् ये जनेषु मलिम्लवः सेना सह तस्कराः मने ये कक्षेषु अघाय वैत्यघायवः तान् ते दधामि जम्भयोः यः अस्मभ्यमित्यस्माभ्यम् अरादीयात् यः च नः द्वेषते जनः निन्दात् यः अस्मान् दीप्सात् च सर्वम् तम् अस्मसा कुरु संशितमिति संशिवम् मे ब्रह्मा संशितमिति संशिवम् वीर्यम् बलम् संशितमिति संशिवम्
क्षत्रं जिष्णो यस्य अहम् अस्मि पुरोहित इति पुराहितः उदिति एषां बाहु इति अतिरम् उदिति वच्चः उदिति भूबलम् शृणोमि ब्रह्मणः अमित्रान् उदिति नयामि स्वान् अहम् दृशानः रुक्मः उर्यादिति अद्योत् दुर्मर्षमिति दुः वर्षम् आयुः श्रिये रुजानः अग्निः अमृतः अभवतो वयोभिर्दिवयः येनम् द्यौः अजनयत् सुनेता इति सुनेताः विश्वा रूपाणि प्रतीति मुञ्चते कविः प्रेति असावीत् भद्रम् विपद इति द्विपदे चतुष्पद इति चतुः पदे वीति नाकम् अक्षतो सविता परेण्यः अन्विति प्रजाणमिति प्रायाणम् उषसः वीति राजति न दोषासा समनसे सा मनसा रूपे इति वि रूपे स्थापयेते इति शिशुम् एकम् समीची इति यावाक्षामा रुक्मः अन्तः वीति भाति देवाः अग्निम् धारयन् द्रविणोदा इति द्रविणः गाः सुपर्ण इति सुपर्णः ऋत्मान त्रिवृदिति त्रिवृदो ते शिरः गायत्रम् चक्षुः स्तोमः आत्मा सामते मनोः वामदेव्यमिति वाम देव्यम् बृहद्रथन्तरे इति बृहदो रथन्तरे पक्षौ यज्ञायज्ञिनम् पुरुक्षम् छन्दागुंसि अङ्गानि निष्णीयाः सभाः यजोगुंषि नाम सुपर्ण इति सुपर्णः असीतरुत्मान दिवम् गच्छा सुवः पथाग्नेयम् यज्ञम् अध्वरम् विश्वतः परिभूरिति परिभूः असि सः इतो देवेषु गच्छति सोमायाः मयो भुव इति मयः भुवः ऊतयः सन्ति दाशुषे ताभिः अविता भव अग्निः मूर्धा भुवः त्वम् नः सोमाया ते धामानि सवितुः वरेण्यम् भर्गः देवस्य धीमहि धियः यः नः चोदयादिति प्रचोदयात् अजिते यतो चक्रमान् वैर्ये जये दीनैः दक्षैः प्रभूतिति प्राभूति पूरुषत्वदेति पूरुषात्मदा देवेषु च सवितः मानुषेषु च त्वम् नः अत्र सुवदातु अनागसः चोदयित्री सुकृतानाम् चेतन्ति सुमतीनामिति सु मदीनाम् यज्ञम् दधे सरस्वती पावी रवी कन्या चित्रायुरिति चित्रा आयुः सरस्वती वीरपत्नीति वीरापत्नी धियम् धातुग्नाभिः अच्छिद्रम् शरणम् सजोषा इति सा जोषाः दुराधर्षमिति दुः आधर्षम् गृणते शर्मा जगंसतो पूषागाः हेतु नः पूषा रक्षतु अर्वतः पूषा कार्यम् शनोतु नः शुक्रम् ते अन्यदो यजतम् ते अन्यदो विषुरूपे इति विषुरूपे अहनि इति द्योः इवा असि विश्वाः हि मायाः अधि स्वधा वयिनि स्वधा महाभद्रा ते पूषन्नो इहागातिः अस्तु ते अवर्धन्ता स्वतवसैति स्वा तवसः महित्वनेति महित्वना एति नाकम् अस्थोः उरु चक्रिरे सदः विष्णुः यतोः आवद वृषणम् मदच्युतमिति मदाच्युतम् परः नासीदन्न अधीति बहिषि प्रिये प्रेति चित्रम् अर्कम् गृणते पुराय मारुताय स्वतवसैति स्वा तमसे भरध्वम् ये सहागुंसि सहसा सहन्ते
सृजते अग्ने पृथिवी मखेभ्यः विश्वे देवा विश्वे देवा द्यावानः पृथिवी इति इमं सिद्धम् अद्य स्पृशमिति दिवि स्पृशम् यज्ञम् देवेषु यच्छता प्रेति पूर्वजे इति पूर्वजे पितरा नव्यसिभिः कीर्भिः कृणध्वम् सदने इति एति नः द्यावा पृथिवी इति द्यावा पृथिवी दैव्येन जनेन यातम् महीवाम् अग्निम् स्तोमेन समिधान इति संविधानः अनत्यम् हव्या देवेषु महादहतु सः हव्यवाडिति हव्या पाट् अमर्त्यः ऋषिको दूतः च नोहितः अग्निः धिया समिति अन्वदीशम् नः भवन्तु वाजे वाज इति वाजे वाजे विष्णोः क्रमः असि अभिमातिहेत्यभिमाति हा गायत्रम् छन्दः एति रोह पृथिवीम् अनुवीति क्रमस्व निर्भक्त इति निःभक्तः सहायम् विष्मः विष्णोः क्रमः असि अभिषस्ति हेत्यभिषस्ति हा विष्णुहम् छन्दः एति रोह अन्तरिक्षम् अनुवीति क्रमस्व निर्भक्त तैः भक्तः सहायम् विष्मः विष्णोः क्रमः असि अरातीयतः अन्ता जागतम् छन्दः येति रोह दिवम् अनुवीति क्रमस्व निर्भक्त इति भक्तः सहायम् विष्मः विष्णोः क्रमः असि शत्रुयत इति शत्रुयतः अन्ता आनुष्टुभैत्यानुस्तुभम् छन्दः एति ोहादिशः अनुवीति क्रमस्व निर्भक्त इति निःभक्तः सहायम् विष्मः अक्रन्दतु अग्निः स्तनयन्नो इवाद्योः क्षाम रेरिहतु विरुधः समञ्जन्निति सहम् अञ्जन् सद्यः ज्ञानः वीतिः एति रोदसी इति भानुना भाति अन्तः अग्ने अभ्यावर्तिन्नित्यभि आवर्तिन् अभीति नः एति वर्तस्व आयुषा वर्त्यथा संज्ञा मेधया प्रजयेति प्राजया धनेन अग्ने अङ्गिरः शतम् ते सन्तु आवृत इत्यावृतः सहस्रम् ते उपावृत इत्युप आवृतः तासाम् पोषस्य पोषेण पुनः नः नष्टम् एति कृधि पुनः नः रयिम् एति कृधि पुनः ऊर्जा इति वर्तस्व पुनः अग्ने इषा आयुषा पुनः नः पाहि विश्वतः सहार्यानीति वर्तस्व अग्ने पिन्वस्व धारया विश्वप्स्नियेति विश्वाप्स्निया विश्वतः परि उदिति उत्तममित्युतमम् वरुणापाशम् अस्मद् अवेति अथमम् वीति मध्यमम् श्राय अथ वयम् आदित्या व्रते तवासः अभिजनये स्याम एति आहारुषम् अन्तः अभूः ध्रुवः विष्ठा अविचाचलि नित्यवीचाचलिः विषः सर्वाः आञ्छन्तो अस्मिन् राष्ट्रम् अधीति अग्रे बृहन् उषसाम् ऊर्ध्वः अस्थातु निर्जग्मिवानिति जहि जग्मिवान् तमसः ज्योतिषा एति अगात् अग्निः भानुना उषतास्वङ्गैरिसु अङ्गः एति जातः विश्वा सद्मानि अप्राह सीतात्मम् मातुः अस्याः उपस्थैत्युपास्थे विश्वानि अग्ने वयुनानि विद्वान् मा एनाम् अर्चिषा मा कवसा
अभिदेशोचः अन्धः अस्याम् शुक्रज्योतिरिति शुक्राज्योतिः वीति भाहि अन्धः अग्ने रुचा त्वम् मुखायै सदने स्मे तस्याः त्वम् हरसा तपन्नो जातमेधैति जाता वेदः शिवः भव शिवः भूत्वा अग्न्यम् अग्ने अथो इति सीता शिवः त्वम् शिवाः कृत्वा दिशः सर्वाः स्वाम् योनिम् इह एति असदः हंसः शुचिषदिति शुचि सत् वसुः अन्तरिक्षस नित्यन्तरिक्ष सत् होदाः वेदिषदिति वेदी सत् अतिथिः द्रोणसदिति द्रोण सत् दृषदिति द्रो सत् वरसदिति वर सत् ऋतसदित्युता सत् व्योमसदिति व्योम सत् अब्जा इत्यभोजाः गोजा इति गोजाः ऋतजा इत्युता जाः अद्रिजा इत्यद्रिजाः ऋतम् बृहद् दिवः परीति प्रथमम् जज्ञे अग्निः अस्मद् द्वितीयम् परीति जातवेदा इति जाता वेदाः तृतीयम् अस्वित्यभोसो ब्रह्मणा इति ब्रह्मणाः अजस्रम् इन्धानः एनम् जने स्वाधीरिति स्वाधीः विद्मा ते अग्ने त्रेधा त्रयाणि विद्मा ते सद्मा विभृतमिति विभृतम् पुरुत्रेति पुरोत्रा विद्मा ते नाम परमम् गुहाय विद्मा तम् उत्सम् यतः आजगन्धे जगन्ध समुद्रे वा ब्रह्मणा इति ब्रह्मणाः अस्वित्यपुरुषो चक्षा इति ब्रोचक्षाः इधे दिवः अग्ने ऊधन् तृतीये त्वा रजसि तस्थिवागुंसम् रजस्य योनौ महिषाः अहिन्वन् अक्रन्दद् अग्निः स्तनयन् इवाद्योः क्षामाधेरिहत् वीरुधः समञ्जन्निति सम् अञ्जन् सर्यः यज्ञानः भीतिः अख्यत् एति रोदसी इति भानुना भाति अन्तः उशिर पावकः अरतिः सुमेधा इति सुमेधाः तेषु अग्निः अमृतः नीति धायी इयत्ति धूमम् अरुषम् भरिभ्रद् उदिति शुक्रेण शोचिषाज्ञाम् विरक्षत् विश्वस्य केतुः भुवनस्य गर्भः एति रोदसी इति अपृणात् जायमानः वीणुम् चितु अद्रिम् अभिनत् परायन्निति परायन् जनाः यद् अग्निम् अयजन्त पञ्चाश्रीणाम् उदारः धरुणः रयीणाम् मनीषाणाम् प्रार्पण इति प्रार्पणः सोमगोपा इति सोमगोपाः वसोः सूनुः सहसः अप्सृत्यपुंसु राजा इति भाति अग्रे उषसाम् इधानः यः ते अद्य कृणवत् भद्रशोच इति भद्रशोचे अपूपम् देव घृतवन्तमिति घृतावन्तम् अग्ने प्रेति तम् न या प्रतरामिति प्रातरामस्यः अच्छ अभीति द्युम्नम् देवभक्तमिति देवभक्तम् यविष्ठामेति तम् भजासौ श्रवसेषु अग्ने उक्त उक्त इत्युक्ते उक्ते एति भजास्य माने प्रियः सूर्ये प्रियः अग्ना भवति उदिति जातेन भिनदत् उदिति जनित्वैः त्वाम् अग्ने यजमानाः अन्विति द्योन् विश्वाः वसूनि दधिरे वार्याणि सह द्रविणम् इच्छमानाः व्रजम् गोमन्तमिति गोमन्तम् कुशिलः भीति बभ्रुः दृशानः रुक्मः कुर्या भीति अद्यौत् दुर्मर्षमिति गोमर्षम् आयुः श्रिये रुजानः अग्निः अमृतः अभवत् वयोभिरिति वयः भिः यद् एनम् योः अजनयत् सुरे
सूरेता इति सूरेताः अन्नवत इत्यन्नापते अन्नस्य नः देहि अन्नमेवस्य सुष्मिणः प्रेति प्रदातारमिति प्रदातारम् तायुषः ऊर्जम् नः देहि द्विपदैति द्विपदे चतुष्पद इति चतुःपदे उदिति उत्वा विश्वे देवाः अग्ने भवन्तु चित्तिभिरिति चित्तिभिः सह नः भवा शिवतम इति शिवतमः सुप्रतीक इति सुप्रतीकः विभावसुरिति विभावसुः प्रेति इतो अग्ने ज्योतिष्मान् व्याहि शिरेभिः अर्चिभिरित्यर्चिभिः त्वम् बृहद्भिरिति बृहद्भिः भानुभिरिति भानुभिः भासन्नो वाहिंसि प्रजा इति प्राजाः समिधेति संविधा अग्निम् दुमस्यता घृतैः बोधयता अतिथिम् एति अस्मिन् हव्या ज्योतना प्रप्रेति प्राप्रा अयम् अग्निः भरतस्य शृण्वे इति गतो सूर्यः न रोचते प्रहल्भाः अभीति यः पूर्वम् मृतनासो तस्थौ दीनाय दैव्यः अतिथिः शिवः नः आपः देवीः प्रतीति गृह्णीता भस्म एतत् स्योने क्रुद्धम् सुरभौ लोके तस्मै नमन्दाः सुपत्नीरिति सुपत्नीः माता इव पुत्रम् विभृता स्विति एनम् अस्वित्यपुरुषो अग्ने सधिः तव सह ओषधीः अन्विति रुध्यते गर्भे सन्न जायते पुनः गर्भः हि ओषधीनाम् गर्भः वनस्पतीनाम् गर्भः विश्वस्य भूतस्य अग्ने गर्भः अपान् असि प्रसद्येति प्रासद्य भस्मना योनिम् अपः च पृथिवीम् अग्ने संसृज्येति संसृज्य मातृभिरिति मातृभिः त्वम् ज्योतिष्मान् पुनः एति असदः पुनः आसद्येत्या सद्या सदनम् अपः च पृथिवीम् अग्ने शेषे मातुः यथा उपस्थयित्युपास्थे अन्तः अस्याम् शिवतम इति शिवतमः पुनः ऊर्जानीति वर्तस्व पुनः अग्ने निशा आयुषा पुनः नः पाहि विश्वतः सह रय्यानीति वर्तस्व अग्ने पिण्वस्व धारया विश्वप्स्नियेति विश्वाप्स्निया विश्वतः परि पुनः आदित्याः रुद्राः वसवः समिति इन्धताम् पुनः ब्रह्माणः वसुनीथेति वसो नीथा यज्ञैः घृतेन त्वम् तनुवः वर्धयस्व सत्याः सन्तो यजमानस्य कामाः बोध नः अस्य पचसः यमिष्ठ मगोनिष्ठस्य प्रभृतस्येति प्राभृतस्य स्वधाम इति स्वधा वः पीयति त्वः अन्विति त्वः गृणाति वन्दारुहोते तनुवम् वन्दे अग्ने सह बोधि सूरिः मघमेति मघा वसुदामेति वसुदामा वसुपतिरिति वसुपतिः युयोधि अस्मद् द्वेषागुंसि अपेति इतावीति इतावीति च सर्पता अतः ये अत्र स्था पुराणाः ये च नूतनाः अदात् इदम् यमः अवसानमित्यवासानम् पृथिव्याः अक्रन्न इमम् पितरः लोकम् अस्मै अग्नेः भस्म असि अग्नेः पुरेशम् असि संज्ञानमिति संज्ञानम् असि कामधरणमिति कामधरणम् मयि ते कामधरणमिति कामधरणम् भूयात् समिति याः वः प्रियाः तनुवः समिति प्रिया हृदयानि वः आत्मा वः अस्तु सम्प्रिय इति सम्प्रियः सम्प्रिय इति सम्प्रियाः तनुवः मम अयम् सः अग्निः यस्मिन् सोमः इन्द्रः
सुतं दधे जठरे पावशानः सहस्रियं वाजरम् अत्यं ना सप्तिं ससवानिति सा समान सन्नस्तुयसे जातवेद इति जाता वेदः अग्ने दिवः अर्णम् अच्छा जिगासि अच्छा देवान् ऊचिषे धिष्णियाः ये याः परस्तात् रोचने सूर्यस्य याः च अवस्तात् उपतिष्ठन्त इत्युपतिष्ठन्ते आपः अग्ने यतो ते दिवि वर्चः पृथिव्यां यतो ओषधीषु अप्सृत्य पुंसो वायत्रायेण अन्तरिक्षम् कुरु आततन्थेत्या ततन्थ त्वेषः सः भानुः अर्णवः दृचक्षा इति दृचक्षाः प्रेष्या सः अग्नयः रावणेभिरिति प्रावणेभिः स जोषस इति सा जोषसः जुषन्दाम् हव्यम् आहुतमित्याहुतम् अनवीवाः इषः महीयाम् अग्ने पुरुदपुंसमिति पुरुदपुंसम् सनिम् गोः शश्वत्तममिति शश्वत्तमम् हवमानाय साधा स्यात् नः सूनुः कनयः विजामेति विजावा अग्ने सा ते सुमतिरिति सुमतिः भूतो अस्मे इति अयम् ते योनिः हृत्वियः यतः जातः अरोचथाः तम् जानन् अग्ने एति रोहाथ नः वर्धया रयिम् चिद् असीतया देवतया अङ्गिरस्वत् ध्रुवा सीता परिचिनिति परिचिद् असीतया देवतया अङ्गिरस्वत् ध्रुवा सीता लोकम् पृणा छिद्रम् पृणा अथो इति सीता शिवा त्वम् इन्द्राग्नि इति इन्द्र अग्नि त्वा बृहस्पतिः अस्मिन् अशेषदन्नो ताः अस्या सोददोहस इति सोददोहसः सोमम् श्रेणन्ति पृश्नयः जन्मन् देवानाविषः त्रिषु एति रोचने दिवः समिति इदम् समिति कल्पेथा संमृजाविति संप्रियो रोचिष्णो इति सुमनस्य मानाविति सोमनस्य मानौ इषम् ऊर्जम् अभीति संवसानाविति संवसानौ समिति वामनागुंसि समिति व्रता समिति ऊचित्तानि एति अकरम् अग्ने पुरीष्या अधिपायित्यधिपाः भवात्वम् नः इषम् ऊर्जम् यजमानाय धेहि पुरीष्यः त्वम् अग्ने रजिमानिति रजिमान् पुष्टिमानिति पुष्टिमान् असि शिवाः कृत्वा इषः सर्वाः स्वाम् योनिम् इह एति असतः भवतम् नः समनसाविति समनसौ समोकसाविति सम् ओकसौ अरेपसौ मा यज्ञम् हिगोसिष्टम् मा यज्ञपतिमिति यज्ञापतिम् जातवेदसाविति जाता वेदसौ शिवौ भवतम् अद्य सः माता इव पुत्रम् पृथिवी पुरीष्यम् अग्निम् स्वे योनौ अभाः उखाम् विश्वैः देवैः ऋतुभिरित्युतोभिः संविधान इति संविधानः प्रजापतिरिति प्रजापतिः विश्वकर्मेति विश्वकर्मा वीति मुञ्चतु यत् अस्य पारे रजसः शुक्रम् ज्योतिः अजायत तद् नः परुषत् अदिति द्विषः अग्ने वैश्वानर स्वाहा नमः स्विति ते निरृत इति निहृते विश्वरूप इति विश्वरूपे अयस्मयम् वीति चुरा बन्धम् एतम् यमेनात्मम् यम्या संविधानेति संविधाना उत्तममित्युतोत्तमम् नागम् अधीति रोहया इमम् यते देवी हृदिर्दिनिः हृदिः आपबन्धेत्या
ग्रीवासु अविचर्त्यमित्यभिचर्त्यम् इदं ते तदवीति स्यामि आयुषः न मध्यात् अथ जीवः इमम् अद्धि प्रमुक्त इति प्रामुक्तः यस्याः ते अस्याः क्रूरे आसन् जहोमि एषाम् बन्धानाम् अवसर्जनायेत्यवासर्जनाय भूमिः इति जनाः विदुः निरृतिर्दिनिः ऋतिः इति अहम् परीति वेदा विश्वतः असन्वन्तम् अयजमानम् इच्छास्तेन इत्याम् तस्करस्य अन्विति एषि अन्यम् अस्मदु इच्छा सा ते इत्यामः देवी निरृत इति निःभ्यम् अस्तु देवीम् अहम् निरृतिमिति निःहृतिम् वन्दमानः पिता इव पुत्रम् वसये वचोभिरिति वचः विश्वस्य जायमानस्य वेदा शिरशिर इति शिरः शिरः प्रतीति सूरीति चष्टे निवेशन इति निवेशनः सङ्गमन इति सङ्गमनः वसूनाम् विश्वा रूपा अभीति चष्टे शचिभिरिति शचिभिः देवः इव सविता सत्यधर्मेति सत्या धर्मा इन्द्रः नाथस्थौ समर इति सम् अरे पथीनाम् समिति परत्राः दधातना निरिति आहावानित्याहावान् कृणोतना सिञ्चामहै अवटम् उद्रिणम् वयम् विश्वास्तम् अक्षितम् निष्कृताः वमिति निष्कृता आहावम् समरम् स्वरत्रमिति सुवरत्रम् सुषेचनमिति सुसेचनम् उद्रिणम् सिञ्चे अक्षितम् शीला युञ्जन्ति कवयः युरामीति तन्वते पृथक् धीराः देवेषु सुम्नया युरक्ता शीलाभीति युगा तनोता कृते योनौ वपता इहा बीजम् गिराजा सृष्टिः सभरा इति सा भराः असद् महानेदीयः इदु शृण्या सक्वम् एति अयत् लाङ्गलम् वीरवम् सुषेवमिति सुषेवम् सुमतित् सर्वेति सुमतित् सरु उदिति इदु कृषति गा अविम् प्रफर्व्यमिति प्राफर्व्यम् च पीवली प्रस्थावदिति प्रस्थावदु रथवाहनमिति रथा वाहनम् शुनम् महाफालाः वीति तुलन्तो भूमिम् शुनम् कीनाशाः अभीति यन्तो वाहान् शुनम् पर्जन्यः मधुना पयोभिरिति पयः भीः शुनाशीला शुनम् अस्मासु धत्तम् कामम् कामदुःख इति कामदुःखे दुःख्वा मित्राय वरुणाय च इन्द्राय अग्नये पूष्णे ओषधीभ्य इत्योषधीभ्यः प्रजाभ्य इति प्राजाभ्यः हृदेन सीता मधुना समक्तेति सम् अक्ता विश्वैः देवैः अनुमतेत्यनुमता मरुद्भिरिति मरुद्भिः ऊर्जस्वती पयसा पिन्वमाना अस्मान् सीते पयसा अभ्यावृत्स्वेत्यभि आववृत्स्वायाः जाताः ओषधयः देवेभ्यः त्रियुगमिति त्रियुगम् पुरा मन्दामि बभ्रूणाम् अहम् शरम् धामानि सप्त च शरम् महा अम्बा धामानि सहस्रम् उता महारुहः अथ शतक्रत्व इति शतक्रत्वः यूयम् इमम् मे अगदम् कृता पुष्पावतीरिति पुष्पावतीः प्रसूवतीरिति प्रासूवतीः हरिः अफलाः उता श्वाः
इवासजित्वरीरिति सा जित्वरीः वीरुधः पारयिष्णवः ओषधीः इति मातरः तद् महादेवीः उपेति ब्रुवे वागुंसि विघ्नतेरिति विघ्नतेः इला नमः चातयमानाः अश्वत्थे महाद्विषदनिर्मिति सदनम् पर्णे महावसतिः कृता गोभाज इति गोभाजः किला असथा यद् सनवथा पूरुषम् यद् अहम् भाजयन्नो इमाः ओषधीः हस्ते आदधैत्यादधे आत्मा यक्ष्मस्या नश्यति पुरा जीवगृभ इति जीवागृभ यथा यद् ओषधयः सङ्गच्छन्त इति सङ्गच्छन्ते राजानः सविता इति सम् इतौ इव विप्रहासः उच्यते भिषक् रक्षो हेति रक्षः अमीव चातन इत्यमीव चातनः निःश्रुतिरिति निःकृतिः नाम वः माता अथ यूयम् स्था सङ्कृतिरिति सङ्कृतिः सराः फलत्रिणीः स्थना यत् आमयति निरिति कृता अन्या वः अन्याम् अवतु अन्या अन्यस्याः उपेति अवताः सर्वाः ओषधयः संविदाना इति संविदानाः इदम् मे प्रेति अवतारचः उदिति सुष्माः ओषधीनाम् गावः गोष्ठादिति गोस्तादु इव ईरते धनम् सनिष्यन्तीनाम् आत्मानम् तव पुरुष अतीति विश्वाः परिष्ठा इति परिस्थाः सेनः इव प्रजम् अक्रमुः ओषधयः प्रेति अचुच्यौः यद् किम् चानुवाम् प्रभः याः ते आतस्थुरित्यातस्थुः आत्मानम् याः आविविशुरित्याविविशुः परुः परुरिति परुः परुहूताः ते यक्ष्मम् वीति बाधन्ताम् उग्रः मध्यमशीरिति मध्यमाशीः इवासारम् यक्ष्मा प्रेति पताश्येन विदेविना साकम् वातस्याध्राज्या साकम् नश्या निहाकयेति निहाकया अश्वावतीमित्यश्वावतीम् सोमवतीमिति सोमावतीम् ऊर्जयन्तीम् उदोजसमित्युद् ओजसम् एति वित्से सर्वाः ओषधीः अस्मै अरिष्टदातय इत्यरिष्टादातये याः फलिनीः याः अफलाः अपुष्पाः याः च पुष्पिणीः बृहस्पति प्रसूता इति बृहस्पति प्रसूताः ताः नः मुञ्चन्तु अगौहसः याः ओषधयः सोमराज्ञेरिति सोमराज्ञीः प्रविष्टा इति प्राविष्टाः पृथिवीम् अनुतासाम् त्वम् असि उत्तमेत्युदुत्तमा प्रेति नः जीवातरे सुवा अवपतन्ति नित्यवापतन्तेः अवदन्नो दिवः ओषधयः परीयम् जीवम् अश्च वामहै नासारिष्याति पुरुषः याः च इदम् उपशृण्वन्तेत्युपाशृण्वन्ति याः च दूरम् परागता इति परागताः इह सङ्गत्येति सङ्गत्या सर्वाः अस्मै समिति दत्ता भेषजम् मा वहारिषतु खनिता यस्मै च अहम् खनामि वः विपदिति द्वीपदो चतुष्पदिति चतुःपदो अस्माकम् सर्वम् अस्तु अनातुरमित्यनातुरम् ओषधयः समिति वदन्ते सोमेन सह राज्ञा यस्मै करोति ब्राह्मणः तम् राजन्नु पारयामसि हरिः ओम्। అగ్నిచయనంలో ఉండేటటువంటి అనేక మహామంత్రములు ఔషధి నిర్వాపమని ఇంకా
దాని సంబంధించినటువంటి పూర్వత్తరాంగ కళాపములన్నీ కూడా పారాయణ చేయడం జరుగుతున్నది. అంటే భూమండలం అంతా కూడా చక్కటి ఔషధలతో నిక్షిప్తమై చక్కటి పాడిని పంటల్ని అందించాలనేటటువంటి ఒక ప్రధానమైనటువంటి కోరిక. ముఖ్యంగా మన భారతదేశం వ్యాపారం ప్రధానంగా కలిగినటువంటి దేశం, అలాగే యజ్ఞానుష్ఠానం చేసేటటువంటి కర్మభూమి, అందుకనే దాన్నే వేదభూమి ధర్మభూమి అని అంటాం. యజ్ఞానుష్ఠానం చేయాలి అంటే ఎన్నో ఔషధులు కావాలి, ఎన్నో సమితులు కావాలి. ఆ విధంగా వాటన్నిటికి కావలసినటువంటి అనుకూలమైనటువంటి భూమిని మనం చక్కగా తయారు చేసుకోవటం, దాంట్లో ఔషధని నిక్షేపం చేసుకోవటం, తద్వారా మానవులకే కాదు పశుపక్ష్యాదులకు కూడా కడుపు నిండా ఆహారం అందటం అనేటటువంటిది ఈ మంత్రాల్లో ఉండేటువంటి సారాంశం. ఆ యజ్ఞం యొక్క ఫలమే అలా ఉంటుంది అని మనం భగవంతుని ప్రార్థిస్తూ ఈనాటి పారాయణని శాంతి మంత్రంతో పరిసమాప్తం చేస్తున్నాం. ఓం ఆభిర్గీర్భిర్యదతోనకూనమాప్యాయ హరిభో వర్ధమానః యదాస్తోద్రుభ్యో మహి గోత్రారుజాసి భూయిష్ఠభాజో అధతే శ్యామ బ్రహ్మ ప్రావాదిష్మ తన్నో మాహాసీత్. ఓం శాంతి శాంతి శ్రియః కాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ మంగళం. Ooh.